ओं नमश्चण्डिकायै मार्कण्डुवाच ओं विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः स्वामर्थधारिणीं सर्वमेतदपि जानीयात् मन्त्रणामभिकीलकं स्वपि क्षेममवाप्नोति सततं जप्य तत्परः सिद्धिं तु चाटनादीनीं वस्तूनि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रमात्रेण सिद्ध्यते न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमं हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच गुप्तं चकारसः समाप्तेर्न च पुण्यस्य तं तथापनिमन्त्रिणां स्वपि क्षेममवाप्नोति सर्वमेव न संशयं कृष्णायां वा चतुर्दश्यां मष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसिद्धति इत्थं रूपेण कीलेन महादेवेन कीलितं ज्योनिष्कीलां विधायेन नित्यं जपति संस्फुटं सा सिद्धः स गणः स्वपि गन्धर्वो जायते नरः न चैवापटतस्तस्य भयं क्वापि जायते नापमृत्युवसंजाते मृत्युमोक्षमवाप्नुयात् गं च प्रारभ्य कुर्वीत न कुर्बाण विनश्यति तत् गन्तेव सम्पन्नां मीदं प्रारभ्यते बुधिः शुभगति च किञ्चित् दृश्यते ललनाजनीं तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं सन्निस्तु जप्यमानस्मिन् स्तोत्रे सम्पतिरुचकैः तदा भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परमुख्यः स्तूयते सा न किञ्जनैः।